प्रिय भक्तों, आज रविवार है जो कि भगवान सूर्यदेव जी का दिन है। इसलिए आज हम आपको सूर्यदेव का एक ऐसा चमत्कारी मंत्र बताने जा रहे हैं जिसके नियमित रूप से 108 बार जाप या श्रवण से सूर्यदेव की कृपा आप पर और आपके परिवार पास हमेशा के लिए बनी रहेगी। सूर्यदेव ऐसे देवता हैं जो नियमित रूप से अपने भक्तों को दर्शन देते हैं। रविवार के दिन इनकी पूजा आराधना और मंत्र जाप का विशेष महत्व है। सूर्यदेव को प्रसन्न करने के लिए मात्र 108 बार इस मंत्र का श्रवण काफी है। साथ ही नियमित रूप से सूर्यदेव को अर्घ देकर कई समस्याओं से छुटकारा पाया जा सकता है। साथ ही इस मंत्र के श्रवण से मान सम्मान में वृद्धि, नौकरी में तरक्की और अनेक सफलता के द्वार खुल जाते हैं। अगर आप अच्छी सेहत पाना चाहते हैं और चाहते हैं कि आपकी कार्य करने की क्षमता बढ़ जाए तो आप सूर्यदेव के इस मंत्र का जाप या श्रवण अपने जीवन का एक हिस्सा बना लेना। अगर आप क्षय व्याधि से परेशान हैं और अपने शरीर का रक्त संचार ठीक करना चाहते हैं तो सूर्यदेव के सामने खड़े होकर इस मंत्र का जाप या श्रवण करें। इससे कफ आदि से जुड़े रोग भी दूर होते हैं। साथ ही मानसिक शांति के लिए सूर्यदेव के इस मंत्र का श्रवण करना चाहिए। इससे बुद्धि में भी वृद्धि होती है। आप अपना बल और धैर्य बढ़ाना चाहते हैं तो इस मंत्र का श्रवण पूरी श्रद्धा से करें। इससे आपका कामन धार्मिक कर्मों में लगने लग जाएगा। इस मंत्र के जाप से भक्त का मान सम्मान बढ़ता है, साथ ही सूर्यदेव की विशेष कृपा बनी रहती है। इसके अलावा भक्तों की कल्पना शक्ति भी बढ़ती है। तो आइए सूर्यदेव के इस महामंत्र का श्रवण कर लेते हैं। बस आपको इस मंत्र को अपने घर या दुकान पर मोबाइल फोन में चलाकर श्रवण करना है। साथ ही सूर्यदेव के पवित्र स्वरूप को निहारना है और ध्यान रहे कि इस मंत्र को पूरा 108 बार या इससे भी ज्यादा श्रवण करें। वीडियो पसंद आए तो दिल से एक लाइक जरूर करें और हमारे चैनल मंत्र का ज्ञान को सब्सक्राइब अवश्य करें। कमेंट में जय सूर्यदेव लिखना ना भूलें। मंत्र इस प्रकार है। ओम मेहि सूर्य सहस्रांशो तेजो राशि जगत्पते अनुकंपये मां भक्तया गृहाणार्घय दिवाकरः। ओम मेहि सूर्य सहस्रांशो तेजो राशि जगत्पते अनुकंपये मां भक्तया गृहाणार्घय दिवाकरः। ओम मेहि सूर्य सहस्रांशो तेजो राशि जगत्पते अनुकंपये मां भक्तया गृहाणार्घय दिवाकरः। ओम मेहि सूर्य सहस्रांशो तेजो राशि जगत्पते अनुकंपये मां भक्तया गृहाणार्घय दिवाकरः। ओम मेहि सूर्य सहस्रांशो तेजो राशि जगत्पते अनुकंपये मां भक्तया गृहाणार्घय दिवाकरः। ओम मेहि सूर्य सहस्रांशो तेजो राशि जगत्पते अनुकंपये मां भक्तया गृहाणार्घय दिवाकरः। ओम मेहि सूर्य सहस्रांशो तेजो राशि जगत्पते अनुकंपये मां भक्तया गृहाणार्घय दिवाकरः। ओम मेहि सूर्य सहस्रांशो तेजो राशि जगत्पते अनुकंपये मां भक्तया गृहाणार्घय दिवाकरः। ओम मेहि सूर्य सहस्रांशो तेजो राशि जगत्पते अनुकंपये मां भक्तया गृहाणार्घय दिवाकरः। ओम मेहि सूर्य सहस्रांशो तेजो राशि जगत्पते अनुकंपये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्य। सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ। मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ। मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मे हि सूर्यसहस्रांशो तेजो राशि जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ। मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घ्य दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पयिमां भक्तया गृहाणार्घय दिवाकरः। ॐ मेहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पयिमां भक्तया गृहाणार्घय दिवाकरः।